तत्रापि विशिष्य पदवाक्य प्रमाणेषु अपि च अलङ्कारादि शास्त्रेषु सर्वत्र चर्चा जागर्ति शब्दस्वरूपम् अधिकृत्य। तत्र प्रातिसाख्येष्वपि निरुक्तकार्येष्वपि अन्यत्र पूर्ववर्ती ग्रन्थेष्वपि शब्दचर्चा दरीदृश्यते। तत्र योगिकाः योगरूढाः यौगिकरूढ तत्र रूढाः यौगिकरूढा इति शब्दचतुष्टयं वर्तते। तदुद्देश्य चातुर्विध्यं शब्दानाम् अस्माकं व्यवहारे विशिष्य संस्कृतभाषायाम् इति वयं वच्मः। यतोहि एतादृशा भेदाः विदेशेषु भाषान्तरेषु न लक्ष्यन्ते अपि भारतीयदृष्ट्या। यदि स्वदृष्टिं गृहीत्वा वयं तत्र प्रविशामः तर्हि चतुर्विधा शब्दाः भाषिष्यन्ते, परन्तु तेषां दृष्ट्या तत्र तादृशाः शब्दाः चतुर्विधाः। तर्हि तत्र योगरूढयाः तत्र कथं तावत् भवन्ति तद्विषये न्यायमतं किं प्राचाङ्मतम् नव्यानां मतं पुनः तत्र आधारभूतत्वेन यद् वैयाकरणानां मतं मीमांसकानां मतं तत्र पूर्वपक्षरूपेण तत्सर्वं संगमय्य आचार्यप्रवराः कृपया अस्मान् उपदिशन्तु इति अहं तेषु सनमोवाकं प्रार्थये। ओम। सर्वेषामपि श्रोतृवर्याणां ये समुपस्थिताः सन्ति तेषामपि वयं हार्दं स्वागतं व्याहरामः। डॉक्टर श्यामसुंदर महोदयाः, अमृता यादव, अनुश्रिता, बब्बी शर्मा, दीपक, धनंजय राव महोदयाः, डॉक्टर हरिः, अभय कुमार सांडिल्य महोदयाः, पीतस दास, सोमवीर शास्त्री, ज्ञानश्री, जिनेन्द्र भिलवाड़े महोदयाः, लक्ष्मीनारायण राव महोदयाः, नगेंद्र प्रसाद, परितोष दास महोदया, प्रतिमा गौतम, प्रिया, रचना रस्तोगी, राजलक्ष्मी, संध्या राठौर, शंकर, संतु, सत्या, बलेश एवं बहवः किशोरः, विष्णुः, वाणी शास्त्री, अजयः, सोममण्डल एवं ये केऽपि सन्ति ये केऽपि इदानीमपि अत्र भविष्यन्ति सर्वेषाम् अस्माकं विश्वविद्यालय पक्षतः संस्कृतपाली प्राकृत विभाग पक्षतः आचार्याणां पक्षतः भवतां पक्षतः स्वागतवचांसि सर्वेषां व्याहरामि। ओम। रविदत्त अग्रे निर्भः। ओम। इदानीम् आचार्यचरणेषु प्रार्थ्यते यत्ते कृपया स्ववचोभिः व्याख्यानेन अस्माकम् अत्र ज्ञानवर्धनं कुर्वन्तु, अस्मान् आप्लावयन्तु तावत्। ओम। हेलो हेलो। हाँ, श्रूयते आचार्य, श्रूयते। किं दृश्यते? न दृश्यन्ते इदानीं न दृश्यन्ते। तत् वीडियो उन्मुक्तं कुर्वन्तु। इदानीं ओम प्रणमामि। वदन्तु। स्पीड कम्मिंग इधर जोसित। श्री गुरुभ्यो नमः। हरिः ओम। यश्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृताः सम्बभूव समेन्द्रो मेधया स्पृणोतु। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। सर्वेभ्यः श्रोतृभ्यः हार्दं स्वागतम्। अद्य मया न्यायशास्त्रम् अवलम्ब्य तत्र शब्दचातुर्विध्यं कथं निरूपितं तद्विषये
मीमांसकानाम् अभिप्रायः कः केवलं योगरूढिविषये तस्य विमर्शः कथम् इति यथामति चिन्तये। तत्र कारिकावल्यां श्रूयते पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः शाब्दबोधः फलम्। मया उच्चारितं वाक्यं भवद्भिः श्रूयते पदज्ञानं तत्। तदनन्तरम् एकैकस्य शब्दस्य अर्थः स्मर्यते। ततः स्मृतानाम् अर्थानां परस्परम् अन्वयः प्रतीयते। सः अन्तिमः यः अन्वयबोधः स एव शाब्दबोधः इत्युच्यते। करणं पदज्ञानं पदार्थानाम् अन्वयबोधः फलम्। मध्ये विद्यते पदात् पदार्थस्मरणं सः व्यापारः। फलव्यापारयोर्मध्ये यदस्ति फलकरणयोर्मध्ये यदस्ति सः व्यापारः इत्युच्यते। एवञ्च पदार्थस्मरणं व्यापारः। श्रुतेभ्यः पदेभ्यः पदार्थानां स्मरणं कथं जायते? तत्र वृत्तिः कारणम्। वृत्तिः पदपदार्थयोः सम्बन्धः, तस्य वृत्तिः इति नाम। स च सम्बन्धः शक्तिः लक्षणा इति द्वेधा। शक्तिः मुख्यवृत्तिः इत्युच्यते, लक्षणा अमुख्यवृत्तिः इत्युच्यते। तत्र नैयायिकाः शक्तिः न अतिरिक्तः पदार्थः किन्तु पदपदार्थयो विद्यमाना शक्तिः ईश्वर इच्छारूपा। अयम् अस्मात् पदात् बोद्धव्यः इति ईश्वरस्य या इच्छा अस्ति सैव पदपदार्थयोः सम्बन्धः इति संगिरन्ते नैयायिकाः। तत्र यद्यपि इच्छा अस्ति ईश्वरे, अथापि इच्छायाः विषयः भवति पदार्थः अपि च पदम्। अतः विषयता सम्बन्धेन ईश्वरगता इच्छा पद पदार्थयोः अस्ति। पदं शक्तम् इत्युच्यते, अर्थः शक्यः इत्युच्यते। तत्र पदपदार्थयोः सम्बन्धः शक्तिरूपः मुख्या वृत्तिः ईश्वरेच्छारूपा। सा सर्वत्र नाम संस्कृतभाषा शब्देषु तत्तत् पदविशेषिकावास्य पदार्थविशेषिकावास्य। इदं पदम् इमम् अर्थं बोधयतु, अयम् अर्थः
एतत् पदजन्यबोधविषयो भवति। पदं प्रथम इच्छायां विशेष्यं, द्वितीय इच्छायाम् अर्थः विशेष्यः। सर्वथा इच्छायां पदपदार्थौ विषयौ भवतः। तच्च पदं चतुर्धा विभज्यते नैयायिकैः। योगं, रूढं, योगरूढं, यौगिकरूढम् इति। तत्र नैयायिकानां परिभाषा अस्ति शक्तं पदं। वैयाकरणानां पदम् इतः किञ्चित् भिद्यते। सुबन्तं तिङन्तं च पदं, सुप्तिङन्तौ पदसंज्ञे भवतः। परन्तु रामेण गम्यते इत्यत्र वैयाकरणरीत्या रामेण इति एकं पदं, गम्यते इति पदान्तर पदद्वयम्। नैयायिकमते अत्र पदचतुष्टयम् अस्ति। रामेण इत्यत्र राम इति प्रातिपदिकं, तृतीया विभक्तिः इति पदद्वयम्। कुतः? राम इति पदमपि शक्तं, तृतीया विभक्तिरपि शक्ता। एवं गम्यते इत्यत्र गमुधातुरपि अर्थवान् शक्तं पदं, ते इति प्रत्ययोऽपि कृतौ शक्तः। अतः शक्तं पदम् इति नैयायिकपरिभाषायां प्रातिपदिकमपि पदं, प्रत्ययोऽपि पदम्। अत्र शक्तं यत् पदमस्ति प्रातिपदिकं, तत् चतुर्धा विभज्यते। यौगिकं पदं, रूढं पदं, योगरूढं पदं, यौगिकरूढम् इति। प्रायः चतुर्थोऽयं प्रकारः दर्शनान्तरेषु विरलः। तत्र रूढं पदं नाम यत् पदं समुदायशक्त्या अर्थं बोधयति तत्पदं रूढं। तत्र पदपदार्थसम्बन्धः रूढिः इत्युच्यते। रूढं पदं, रूढ्या ज्ञाप्यः अर्थः, समुदायशक्तिः। पदे नैके वर्णाः भवन्ति, वर्णसमुदायः पदं। गौः इति पदम् अस्ति। अत्र वर्णत्रयं, गकारः, औकारः, विसर्गः इति वर्णसमुदायः गौः इति पदम्। तस्य समुदायस्य अर्थबोधकत्वम् अत्र। गौः इति पदं शास्त्रादिवन्तं पिण्डं बोधयतु इति ईश्वरस्य इच्छा। तत्र गकारस्य कश्चन अर्थः, औकारस्य कश्चन अर्थः इति भेदः नास्ति। एवञ्च घटः, पटः, गौः इत्यादि पदं समुदायशक्त्या अर्थं बोधयति इति कृत्वा एतानि पदानि रूढानि इत्युच्यन्ते।
अवयवशक्त्या अर्थबोधकं पदं यौगिकम् इत्युच्यते। पदस्य कस्यचन भागा भवन्ति। इदं प्रातिपदिकम्, अयं प्रत्ययः इति विभागः भवति। प्रत्यय प्रातिपदिक विभागः अखण्डस्य शब्दस्य अवयवः इति परिगण्यते। यथा पाचक इति पदमस्ति, अत्र पचि धातुः अक इति प्रत्ययः। एवञ्च पाचक इति पदस्य अवयवः धातुः प्रत्ययश्च। अत्र पाचक इति शब्देन कश्चन निर्दिष्टः पुरुषः नैव ज्ञाप्यते। यः पाकं करोति स सर्वोऽपि पाचको भवति। घट इति शब्देन कश्चन आकृतिविशेषवान् कम्बुग्रीवादिमान् अर्थः परिस्फुरति। परन्तु पाचकशब्देन निर्दिष्टः कश्चन पदार्थः, पर्टिक्युलर् व्यक्तिः नैव बुध्यते। किन्तु पाकक्रियाकर्ता यः स सर्वोऽपि यः कोऽपि भवतु सः बोध्यते। अतः अत्र पाचक इति समुदायस्य, प्रातिपदिकप्रत्ययसमुदायस्य काचन शक्तिर्नास्ति। पचु धातोः शक्तिरस्ति, अक प्रत्ययस्य शक्तिरस्ति। तथा च प्रातिपदिक प्रत्ययशक्त्या पाचक इति पदं पाककर्तारं बोधयति। तथा च अवयवशक्त्या अर्थबोधकं पदं यौगिकम् इत्युच्यते। तथा च पाककर्ता योगवृत्त्या लभ्यो अर्थः। पाचक इति पदं यौगिकम् इति भण्यते। इतः परं योगरूढं, यद्यपि यौगिकं पदम् अवयवशक्त्या अर्थबोधकम्, नाम पाचक इति पदस्य कोऽपि अर्थः समुदायशक्त्या बोध्यः नास्ति। अत एव इदं वाक्यतुल्यम् इति परिगण्यते। वाक्यतुल्यम्। वाक्ये रामः गच्छति इति वाक्यमस्ति। अस्य वाक्यस्य अवयवः रामः इति पदं, गच्छति इति क्रियापदम्। गच्छति इत्यत्र गमधातुः कञ्चन अर्थं बोधयति, तिप्रत्ययः अर्थं बोधयति, राम इति प्रातिपदिकम् अर्थं बोधयति, सुप्रत्ययोऽपि अर्थम्। एवञ्च वाक्यस्य अवयवभूतानि इमानि पदानि स्वीयया शक्त्या अर्थं बोधयन्ति। तद्वत् पाचक इति पदं स्व अवयव पचि धातुः अक प्रत्ययः शक्त्या अर्थं बोधयति। अतः वाक्यतुल्यम् इदम्। वाक्ये एतावान् यौगिकपदस्य वाक्यस्य च भेदः। वाक्ये पदानि व्यस्तानि भवन्ति, रामः गच्छति इति। अत्र तु समस्तम् एकं भवति, पाचक इति। तथा च यौगिकानि पदानि अवयवशक्त्या अर्थबोधकत्वात् वाक्यतुल्यानि इत्युच्यन्ते। यद्यपि शक्तं पदम् इति परिभाषा पाचकपदे
नैव संगच्छति। कुतः पाचक इति समुदायस्य कुत्रापि शक्तिर्नास्ति। पचु धातोः अर्थः अस्ति, अक प्रत्ययस्य अर्थः अस्ति, तदुभयं शक्तं पदम्। पाचक इति पदं वाक्यवत् अशक्तम्। तथा च पदत्वं कथम् इति काचन शंका अत्र समुन्मिषति। परन्तु पाचक पदं नाम पचु धातूत्तर अक प्रत्ययः। पचु धातुः पूर्वः, अक प्रत्ययः परः, पचु धातूत्तर अक प्रत्ययत्वं पाचक पदत्वम्। इदं च शक्तं। पचु धातूत्तर अक प्रत्ययः, अक इति यः प्रत्ययः सः शक्तः। अतः पाचक पदं शक्तम् इति भण्यते इति रामरुद्र्याम् अयं विषयः मुक्तावली दिनकरी रामरुद्र्याम् अयं विषयः निरूपितः। तथा च पाचक इति वाक्यतुल्यमपि इदं पदं शक्तं पदम् इति परिभाषायाम् अन्तर्भवति। इतः परं योगरूढम् यः शब्दः अवयवशक्त्या अर्थं प्रतिपादयति, एवं समुदायशक्त्यापि अर्थं बोधयति, एकमेव अर्थं, स शब्दः योगरूढः इत्युच्यते। तस्य अवयव अखण्डस्य शब्दस्य अवयवानामपि प्रत्येकम् अर्थः अस्ति, समुदायस्यापि अर्थः अस्ति। उभौ मिलित्वा एकम् अर्थं बोधयतः। यथा पंकजपदम्। अत्र पदद्वयमस्ति। पंक इति पदं ज इति जनेर्डः धातुः, धातुजन्यं रूपं ज इति। तत्र पंकशब्दस्य कीचड् पंकः अर्थः, ज इत्यस्य जायमानः अर्थः। सप्तम्यां जनेर्डः पंके जायमानः पंकजं, जायमानं पंकजम्। अत्र अस्य शब्दस्य अवयवः अस्ति पंक इति ज इति। अनयोः शक्त्या प्रत्येकम् एको अर्थः अस्ति, पंके जायमानम्। पंके जायमानं कृमिकीटादिकमपि अपि भवति, भेकोऽपि भवति, कुमुदमपि भवितुमर्हति। परन्तु पंकजपदं प्रयुज्यते केवलं कमले। अतः कुमुदादौ पंकजत्व धर्मस्य प्रवृत्तिनिमित्तस्य विद्यमानत्वेपि पंकजपदस्य प्रयोगो नास्ति। तदर्थं पंकजशब्दस्य प्रकृतिप्रत्ययसमुदायात्मकस्य समुदायशक्तिः स्वीकृता। तच्च पद्मत्वावच्छिन्नम् अत्र शक्यम्। जाति विशिष्ट व्यक्तिः पदवाच्यः। घट इत्यस्य घटत्व विशिष्टो यथा शक्यः, पंकजपदस्य पद्मत्व विशिष्टः अर्थः। तत्र पद्मत्वं जातिः,
तद्विशिष्टं कमलं शक्यं तथा च पंकजपदं योगवृत्त्या पंकजनिकर्तृ पंके उत्पन्नं पंकजातम् इति पंकजातत्वविशिष्ट अर्थं योगशक्त्या बोधयति। तमेव अर्थं पद्मत्वावच्छिन्नं बोधयति पंकजपदम्। अत्र पंकजपदात् पंके जातं पद्मम् इति बोधो जायते। विचित्रमिदं पदं पश्यतु। पंकजपदात् अर्थद्वयं बुध्यते, पंकजातं पद्मञ्च। तयोः अभेदेन अन्वयः। तथा च पंकजातं पद्मम् इति पंकजपदात् बोधः। पश्यन्तु, हरिपदस्य सूर्योऽपि अर्थः अश्वोऽपि अर्थः अनेकार्थः इत्युच्यते हरिपदं। तत्र सूर्यस्य अश्वस्य च एकपदबोध्यस्य परस्परम् अन्वयः नास्ति। सूर्याभिन्नः अश्वः इति वा, सूर्यसमारूढः अश्वसमारूढः सूर्यः इति वा, हरिशब्दार्थभूतयोः अश्वसूर्ययोः परस्परम् अन्वयः नास्ति। परन्तु अत्र पश्यन्तु, पंकज अत्र बोध्य अर्थः पंकजातः पद्मत्वावच्छिन्नः पद्मत्वजाति विशिष्टः। तयोरेव परस्परम् अन्वयबोधः पंकजातं पद्मम् इति। यद्यपि एकपदार्थः अपरपदार्थेन साकम् अन्वीयते, शाब्दबोधे एकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते इति व्युत्पत्तिवादः गदाधरभट्टस्य वाक्यम्। एवञ्च अन्वयबोधार्थं पदद्वयम् अपेक्षितम्। नीलः घटः, नीलपदार्थस्य घटपदार्थे अन्वयः, नीलपदार्थस्य नीलपदार्थे अन्वयः नैव भवति। परन्तु अत्र पश्यन्तु, पंकजपदार्थः पंकजातः अपि च पद्मत्वावच्छिन्नः, तयोः अभेदेन अन्वयः। नीलः घटः इत्यत्र नीलाभिन्नो घटः इति पदद्वयबोध्ययोः अर्थयोः अभेदेन अन्वयः। अत्र परं पंकज इति एकेनैव पदेन बोधितयोः अर्थयोः परस्परम् अभेदेन अन्वयः। एवञ्च पंकजातं यत् पद्मं पंकजाताभिन्नं पद्मम् इति अभेदेन अन्वयबोधः एकपदोपस्थितयोः अर्थयोः। एतत्तु किञ्चित् वैलक्षण्यं योगरूपपदे। अस्य उदाहरणं यच्छन्ति तार्किकाः आख्यातपदं गच्छति इत्यत्र ति प्रत्ययस्य वर्तमानकालः लट्लकारे वर्तते। वर्तमानकालः ति इति प्रत्ययस्य न्यायमते कृतिः अर्थः। कालः कृतिः प्रयत्नः इति अर्थद्वयम्। कालः कृतौ अन्वेति, वर्तमानकालीना कृतिः। आख्यातप्रत्यये कालरूपो अर्थः, कृतिरूपश्च अर्थः एकपदबोध्योऽपि यथा तत्र परस्परम् अन्वयः वर्तमानकालिका कृतिः इति।
तथा पंकज इति योगरूढ़ शब्देपि एकपदबोध्ययोः पंकजात पद्म रूपयोः अर्थयोः परस्परम् अन्वयः एवञ्च पंकजातं पद्मम् इत्यत्र बोधो भवति। इतः परम् अत्र विशेषविचारः कर्तव्यो अस्ति। अग्रे पश्यामः। यौगिकरूढम् उक्त्वा तदनन्तरम् अत्र विशेषचिन्तनं कुर्मः। यौगिकरूढं नाम यत्पदं योगवृत्त्या एकमर्थं रूढ्या अपरमर्थं बोधयति तत् यौगिकरूढम्। योगरूढे योगवृत्त्या रूढ्या च बोध्यमानः अर्थः एक एव। यौगिकरूढे योगवृत्त्या बोध्यः अर्थः एकः, रूढ्या बोध्यो अर्थः अन्यः। तत्र योगरूढ्योः समावेशः। अत एव कैश्चिद्भिः अत्र वृत्त्यन्तरत्वं त्यक्तं। वृत्तिद्वय समावेशः न तु वृत्त्यन्तरमिदं। तुरीया वृत्तिः वृत्तिद्वयमत्र समाविष्टमस्ति एकस्मिन् पदे। तस्य उदाहरणम् उद्भित्पदम्। उद्भिदाययेत पशुकामः। अत्र उद्भिदा नाम उद्भिन्नामकयागेन। उद्भित्पदं यागे रूढमस्ति। तथा च रूढ्या उद्भित्पदं यागं बोधयति। परन्तु उद्भित्वा गच्छति। उद्भित् भूमिं निर्भिद्य बहिरागच्छति अंकुरादिकं तरुगुल्मादिकम्। उत् भित् उत् उपसर्गपूर्वक भिदृविदारणे धातु। तत्र उत् शब्दस्य उद्भेद कर्ता नाम उत् शब्दस्य भित् इति धातोश्च पृथक् अर्थं स्वीकृत्य अवयवशक्त्या इदं पदं तरुगुल्मादिबोधकं भवति। एवञ्च समुदायशक्त्या इदं पदं यागस्य बोधकं यागनामधेयम्, अवयवशक्त्या तदेव पदं तरुगुल्मादिबोधकम्। एवञ्च रूढ्या बोध्यो अर्थः एकः, योगेन बोध्यो अर्थः अपरः इति कृत्वा इदं पदं यौगिकरूढमस्ति इत्येवं पदचतुष्टयं नैयायिकैः निरूपितम्। अत्र योगरूढविषये महती विप्रतिपत्तिः अस्ति। नैयायिकापि तत्र किञ्चित् विमर्शात्मकम् अध्ययनं कृतमस्ति नैयायिकैः। तत्र पंकज इति पदस्य अवयवशक्तिः पंकजनि कर्ता इति। केवल अवयवशक्त्या इदं पदं पंकात् जायमाने कुमुदेपि प्रयुज्यतां रूढिं परित्यज्य। यथा हरिशब्दस्य नैके अर्थाः सन्ति। हायः अश्वः इति अर्थं परित्यज्य हरिः उदेति, सूर्यः उदेति। सूर्ये यथा प्रयुज्यते तथा पंकजशब्दोऽपि पंकाज्जायमानः इति योगार्थं स्वीकृत्य रूढिम् अनादृत्य कुमुदेपि शक्तं स्यात् इदं पदम्। तथा च कुमुदेपि अस्य प्रयोगः
केवल योगमाश्रित्य भवतु लक्षणया नैव शक्तिवृत्त्यैव अवयवशक्त्या कुमुदेपि अस्य शब्दस्य प्रयोगः स्यात् इति शङ्कायाम् अत्र प्राचीननैयायिका वदन्ति योगरूढस्य शब्दस्य केवल योगवृत्त्या अन्यत्र प्रयोगे रूढिज्ञानं प्रतिबन्धकम् तथा च पंकजनिकर्तृत्यर्थे कुमुदे प्रयोगे पंकज शब्दः पद्मत्वावच्छिन्ने रूढः इति ज्ञानं प्रतिबन्धकम् अतः पंकजपदं पंकाज्जायमाने कुमुदे नैव स्वरसवृत्त्या शक्तिवृत्त्या प्रयुज्यते प्रतिबन्धकस्य विद्यमानत्वात्। इयम् अगतिकागतिः वृत्तिद्वयमस्ति केवल योगवृत्त्या कुमुदे प्रयुज्यतां भेके प्रयुज्यताम् इति शङ्कायां रूढिज्ञानं प्रतिबन्धकम् इति चिन्तितं प्राचीननैयायिकैः। परन्तु प्रतिबन्धकत्वे कश्चन नियमः अस्ति। जनकज्ञानविघटकं यत् तत् प्रतिबन्धकमिति। इदानीं व्यभिचारज्ञानं किञ्चिदत्र अनुमानखण्डस्य कश्चन विषयः प्रस्तूयते। ज्ञाने ज्ञानान्तरं कथं प्रतिबन्धकम् इति चेत् जनकज्ञानविघटकत्वे तदभावविषयकत्वेन वा बाधज्ञानम् अनुमितो प्रतिबन्धकं हृदः वह्निमान् इत्युक्तौ हृदः न वह्निमान् इति प्रत्यक्षेण गृह्यते। तदभाव विषयक ज्ञान विधया बाधज्ञानं प्रतिबन्धकम्। व्यभिचारज्ञानं सात्याभाववद्वृत्तिः हेतुः इति व्यभिचारज्ञानं। पर्वतः धूमवान् इति ज्ञानं प्रतिबध्नाति व्यभिचारज्ञानं। कथम्? अनुमिति कारणीभूत परामर्श विघटकत्वेन। अस्य विवरणं मया न क्रियते। एवञ्च अनुमिति कारणस्य परामर्शस्य जनकस्य ज्ञानस्य विघटकं भवति व्यभिचारज्ञानम्। एवञ्च तदभावविषयकं यज्ञानं न भवति तज्ज्ञानं जनकज्ञानविघटनद्वारा प्रतिबन्धकं भवति। प्रकृते रूढिज्ञानं केवल योगवृत्त्या कुमुदादौ प्रयोगे तदभावविषयकत्वेन नैव प्रतिबन्धकम्। अतः जनकज्ञानविघटनद्वारैव प्रतिबन्धकत्वं तस्य वक्तव्यं तच्च वक्तुं न शक्यते इति प्राचां मते अस्वारस्यं बुद्ध्वा नवीनाः अत्र परिहारान्तरम् आहुः। किमिति? तत्र व्यक्तिवचनानां सन्निहितपरत्वम् इति कश्चन नियमः नैयायिकमते। सर्वानुभवसिद्धः। व्यक्तिवचनानां व्यक्तिं वक्ति इति व्यक्तिवचनं नाम व्यक्तिवाचकं पदं। घटः इति पदं व्यक्तिं बोधयति, घटत्वम् इति पदं जातिं बोधयति। व्यक्तिवाचकं पदं यदा प्रयुज्यते तदा अस्माकं बुद्धिः सन्निहिते अर्थे भवति। इदानीं घटमानय इत्युच्यते पिता पुत्रं प्रति। पुत्रः नैव आपणं गच्छति किन्तु गृहे यो घटः तमानयति। घट इति पदं व्यक्तिवाचकं पदम्। तत् सन्निहितं गृहस्थं घटं बोधयति न तु दूरस्थं आपणस्थं घटम्।
एवञ्च व्यक्तिवाचकं पदं सन्निहित व्यक्तिबोधकम् इति नियमः। प्रकृते पश्यन्तु, पङ्कजम् आनय इति वदति पिता। पङ्कजनि कर्तृ इति पङ्कजपदस्य एको अर्थः, पद्मम् इति अपरो अर्थः। पङ्कजमानय इत्युक्ते पित्रा पङ्काज्जातं किं स्यात् इति चिन्तायां पङ्कज इति पदमेव रूढ्या पद्मं ज्ञापयति। अतः पङ्कजनि कर्तृ किम् इति शङ्कायां सन्निहितो अर्थः पद्मम्, तस्मिन् पङ्कजनि कर्तृत्वम् अन्वेति। तथा पङ्कजपदा पङ्कजनि कर्तृपद्मम् इत्येव बोधः। अतः कुमुदे असन्निहिते तत्पदात् तस्य स्मरणं न भवति। असन्निहितं कुमुदम्, असन्निहितस्य कुमुदस्य तत्र पङ्कजनि कर्तृत्वस्य अन्वयः कुमुदे न भवति। तथा च केवल योगवृत्त्या कुमुदे कुतो न प्रयोगः? पङ्कजपदेन रूढ्या सन्निहितस्य पद्मे एव, सन्निहिते पद्मे एव योगार्थस्य अन्वयात् कुमुदे नैव प्रयोगः। इत्येवं नवीनाः योगरूढं पदं केवल यौगिके अर्थे मुख्य प्रयोगं फलस्य प्रयोगं वारयन्ति। ननु यदि पङ्कजम् अत्र अस्ति इति पित्रा उक्तं, तत्र विद्यते कुमुदम्, तर्हि पङ्कजम् अत्र अस्ति इति पितृवाक्यं कथं कुमुदे योजनीयम् इति चेत् लक्षणया। यत्र रूढ्यर्थस्य पद्मस्य बाधः कुमुदं प्रदर्श्य इदं पङ्कजम् इत्युच्यते, रूढ्यर्थस्य बाधो जातः। तत्र पङ्कजपदं यद्यपि कुमुदं बोधयति, कुमुदज्ञानं जनयति, परन्तु लक्षणया न तु रूढ्या। परन्तु कुमुदत्वेन रूपेण बोधे न तात्पर्यज्ञानं वक्तुः। पद्मत्वस्य च बाधः तत्र अवयवशक्तिमात्रेण निर्वाहः इत्याहुः। तत्र पङ्कजपदात् कुमुदत्वेन कुमुदस्य बोधः लक्षणया। पद्मस्य बाधो जातः, इदं पङ्कजम् इति कुमुदं प्रदर्श्य प्रयुक्तं, तत्र पद्मत्वं बाधितं, तत्र कुमुदत्वेन कुमुदस्य बोधः कथं लक्षणया। यतः पङ्कजपदस्य कुमुदत्वावच्छिन्न बोधकत्वम् अर्थे तदर्थे शक्तिः नास्ति। अतः कुमुदत्वावच्छिन्नस्य कुमुदत्वेन बोधः लक्षणया। परन्तु कुमुदत्वेन बोधे न तात्पर्यं वक्तुः, पङ्कजनि कर्तृत्वेन बोधे तात्पर्यम्। पङ्कजमत्रास्ति इति कुमुदं प्रदर्श्य यदा वदति, तदा पङ्कजनि कर्तृत्वेन कुमुदस्य बोधो भवति। तत्र रूढ्यर्थस्य बाधज्ञानमस्ति, कुमुदत्वबोधे तात्पर्यं नास्ति। तर्हि कुमुदस्य कथं बोधः भवति? पङ्कजनि कर्तृ इदम्, सः बोधः शक्त्या एव जायते इति नैयायिकानाम् अत्र विमर्शः। एवञ्च पङ्कजशब्दस्य कुमुदे स्वारसिकप्रयोगे रूढिज्ञानं प्रतिबन्धकमिति प्राचां मतम्। शीघ्रमुपस्थिते पद्मे एव अन्वयः, न तु कुमुदे
इति कुमुदे मुख्यप्रयोगः नास्ति इति नवीनानां मतम्। यत्र पङ्कजपदं कुमुदे प्रयुक्तं पद्मस्य वादः तत्र कुमुदत्वेन पङ्कजपदात् कुमुदस्य बोधः लक्षणया। यत्र पङ्कजपदं कुमुदे प्रयुक्तं कुमुदत्वेन बोधे वक्तुः तात्पर्यं नास्ति, पद्मत्वं तत्र नास्ति बाधितं, तदा पङ्कजनिकर्तृत्वेन तादृशे विशिष्टे सन्निवेशे पङ्कजनिकर्तृत्वेन कुमुदस्य बोधः शक्येव इति पङ्कजपदं पद्मस्यापि बोधकं कुमुदस्य कदाचित् लक्षणया कदाचित् केवल योगवृत्त्या कुमुदस्य बोधः इति येषां चिन्तनम्। इतः परम् अत्र शङ्काद्वयमस्ति। केवलं रूढिरस्तु इति एका शङ्का, केवलं योगोऽस्तु रूढिर्मास्तु इत्यपरा शङ्का। मीमांसकानाम् इयं शङ्का। अत्र पङ्कजपदस्य केवल योगवृत्त्यङ्गीकारे पङ्कजनिकर्तरि भेकेऽपि पङ्काज्जायमाने भेकेऽपि पङ्कजपदस्य प्रयोगः स्यात्। अतिप्रसङ्गः भेके पङ्कजपदं नैव प्रयुज्यते। तद्वारणार्थं रूढिः अवश्यम् अङ्गीकर्तव्या। तथा च पङ्कजपदं केवलं यौगिकं चेत् भेकेऽपि मुख्यप्रयोगप्रसङ्गः इत्येतद्वारणाय रूढिः समुदायशक्तिः पद्मत्वावच्छिन्ने पङ्कजपदस्य स्वीकार्य तावदैव अलम्। रूढिमात्राङ्गीकारे कापि क्षतिर्नास्ति, योगमात्राङ्गीकारे अतिप्रसङ्गः अस्ति, रूढिमात्राङ्गीकारे न कोऽपि दोषः। एवञ्च योगं यः अङ्गीकरोति तेनापि रूढिः अङ्गीकार्या इति रूढ्यैवालं योगो मास्तु इति शङ्कायाम् एकं बीजं रूढेः आवश्यकत्वा तयैव अलम् इति। तत्र उपपत्त्यन्तरं कोशे पङ्कजपदं पङ्केरुहं तामरसम् इति कमलपर्याये पठ्यते। तत्र पङ्केरुहम् इत्यादि शब्दैः सह कमलपर्याये पठितत्वात् रूढमेवेदम् इति रूढत्वे कोशे पद्मपदसहपाठः अपरा युक्तिः। तथा च केवल रूढिरेव अस्तु। यद्यपि पङ्कज इति सप्तम्यां जनेर्डः इति अवयव अर्थबोधक सूत्रं जनेः डः सप्तम्य अर्थे उपपदे। अनया किं ज्ञायते? पङ्कशब्दस्य कश्चन अर्थः, ज इत्यस्य तस्मात् जातः इत्यर्थः, अवयवशक्तिः सूच्यते सूत्रेण। तत्र प्रगतिप्रत्ययविभागः सूचितः। अथापि अवयवशक्त्यर्थं नैव तत्सूचनं। पङ्कशब्दस्य अयमर्थः कर्तव्यः, जशब्दस्य अयमर्थः कर्तव्यः इत्यभिप्रायेण सूत्रकारस्य नैव प्रयोगः। शब्दसाधुत्वार्थं जप् इति जनेर्डः इति डप् प्रत्ययः विहितः। तथा च सूत्रं शब्दसाधुत्वमात्रपरम् अवयव अर्थे तस्य तात्पर्यं नास्ति। तत्र किञ्चित् उदाहरणं गौः इत्यस्ति। गच्छति इति गौः, अत्रापि डप् प्रत्ययः अस्ति, परन्तु गौः इत्यस्य गमनकर्ता इत्यर्थः नैव बुध्यते। सुप्तेपि
गवि गोशब्दः प्रयुज्यते। तत्र यथा प्रत्यय प्रकृति विभाग सद्भावेपि अवयव अर्थस्य विवक्षा नास्ति, केवलं समुदाय शक्तिम् आश्रित्य गोशब्दस्य प्रयोगः सुप्तेऽपि गवि। तद्वत् पंकज इत्यत्र प्रकृति प्रत्यय विभागः न योगमधिकृत्य किन्तु शब्द साधुत्वार्थम्। एवञ्च आहत्य पूर्वपक्षः पंकज शब्दे केवल रूढिरस्तु, योगो मास्तु, रूढ्यैव पद्मत्वावच्छिन्नस्य बोधकं भवतु पदम् इति। तत्र चिन्तितं पाचक इति शब्दः प्रयुज्यते। चैत्रः पाचकः इति। अत्र पाचकपदात् पाककर्ता इत्यर्थबोधः अनुभवसिद्धः। अनुभवसिद्धत्वात् तत्र योगार्थः आश्रियते। पंकजपदादपि पंकजनि कर्तृ पंकजातम् इत्यर्थः संस्कृतज्ञान आरंभे बालाः पंकजं कमलम् इति चिन्तयन्ति। गच्छता कालेन प्रकृतिप्रत्यय विवेके सति अन्वर्थमिदं पदम् इति बुद्ध्वा पंकाजातमिदं पुष्पम् अतः पंकजम्। एवञ्च रूढि रेव अस्तु योगो मास्तु इत्येतत् यौगिक अर्थस्य स्फुरणं भवति किल। अनुभवसिद्धस्य कथम् अपलापः। एवञ्च पंकजशब्दात् अवयवार्थस्य पंकाजातस्य बोधेन योगोऽपि अवश्यम् अनुभवानुसारेण अङ्गीकार्यः। इतः परं पूर्वपक्ष युक्तिरस्ति कोशपाठात्। अरे कोशे रूढानामेव पाठः इति नास्ति नियमः। इन्द्रो मरुत्वान् मघवा इत्यत्र शचीपतिः, शचीपति शब्दः प्रयुक्तः इन्द्रे। शच्याः पतिः योगिकोऽयं शब्दः। तस्मात् कोशपाठमात्रेण केवल रूढत्वं निर्णेतुं न शक्यम्। अपरमुदाहरणं दत्तं गोशब्दस्य प्रकृतिप्रत्यय विवेके सत्यपि अवयवार्थ विवक्षा नास्ति, केवल रूढमिति परिगण्यते। तद्वदत्रापि केवल रूढिरस्तु इति। परन्तु गौः इति पदश्रवणे गमनकर्ता इति बोधः कस्यापि न जायते। अतः तत्र अवयवार्थबोधः न अनुभवसिद्धः। तस्मात् रूढत्वमङ्गीक्रियते, योगस्त्यज्यते। प्रत्ययः प्रयोगसाधुत्वार्थम् इति परिगण्यते। परन्तु प्रकृते पंकजशब्दात् पंकाजातम् इति अवयवार्थस्यापि प्रतीयमानत्वात् रूढ्या सह योगोऽपि अवश्यम् अङ्गीकर्तव्यः। तस्मात् केवल रूढिरस्तु इति शंका न युक्ता। इतः परं प्राभाकराणां शंका। ते वदन्ति रूढिर्मास्तु योगेनैव अलम् पंकाजातम् इत्येव अर्थोऽस्तु, पद्मम् इत्यर्थे रूढिर्मास्तु। तर्हि पंकजपदं भेके प्रयुज्यताम्। तत्रापि योग अर्थस्य अन्वयः अस्ति। भेकमुद्दिश्य पंकजमिदम् इति प्रयुज्यताम्। तथा वक्तुं न शक्यते। यथा गोशब्दस्य नैके अर्थाः सन्ति। गाम् आनय इत्युक्ते गोशब्दस्य भूमिः इत्यर्थः अस्ति।
वचनमित्यर्थः अस्ति। शास्त्रादिमान् इत्यर्थोऽस्ति, परन्तु गौरस्ति इत्युक्ते कः अर्थः प्रथमं परिस्फुरति? शास्त्रादिमान्। एवञ्च गोशब्दस्य नैकेषु अर्थेषु रूढिसद्भावेऽपि गौरस्ति इति वाक्यश्रवणे शास्त्रादिमत एव बोधः तथा पंकजमस्ति इति श्रुते कमले प्रयोगप्राचुर्येण व्यवहारः कमले एव लोके प्रवर्तते इति कृत्वा प्रयोगप्राचुर्येण पद्मस्यैव बोधो भवति। तदर्थं रूढ्यङ्गीकारः अस्ति। प्रयोगप्राचुर्यं बहुलप्रयोगं स्वीकृत्य भेकादौ पङ्कजशब्दस्य स्वारसिकप्रयोगः वार्यते। एवञ्च प्रयोगप्राचुर्येणैव कुमुदस्य अभानं पद्मस्य भानञ्च संभवति इति कृत्वा पङ्कजशब्दे रूढिर्मास्तु इति प्राभाकरमीमांसकानां शङ्का। तथा च पङ्कजनिकर्तृ किं? पङ्कजपदात् पङ्कजनिकर्तृ बोधितं किं तत् इति जिज्ञासायां प्रयोगप्राचुर्येण सन्निहितं पद्मं बोध्यते। तथा च योगेनैव प्रयोगो अस्तु। परन्तु इदं न शोभनम् इति नैयायिकाः चिन्तयन्ति। पङ्कजं पद्मम् इति नैव प्रयुज्यते। अयं स्वार्सिकप्रयोगः। पर्यायाणां सह प्रयोगः न कर्तव्यः। अत एव पङ्कजं पद्मम् इति नैव प्रयुज्यते। पङ्कजं पद्मम् आनय, पङ्कजमानय। एतेन किं ज्ञायते? यथा पद्मशब्दः पद्मत्वावच्छिन्ने रूढः तथा पङ्कजशब्दोऽपि पद्मत्वावच्छिन्ने रूढः, न केवलं यौगिकः। यदि केवलं यौगिकः तर्हि पङ्कजशब्दः पङ्काज्जातम् इत्यर्थं वदति पद्मं पङ्काज्जाता भिन्नं पद्मम् इति बोधः वक्तुं शक्यते। नीलो घटः, नीलाभिन्नो घटः इतिवत् यदि पङ्कजशब्दस्य योगमात्रं तर्हि पङ्कजं पद्मम् इति सह प्रयोगः स्यात्। परन्तु केनापि विदुषा सह प्रयोगः पङ्कज पद्मशब्दयोः सह प्रयोगः नैव क्रियते। अतः पङ्कजशब्दस्य पद्मत्वावच्छिन्ने रूढिरपि अस्ति इति ज्ञायते। परन्तु पाचकशब्दः कंचन व्यक्तिविशेषं न बोधयति। पाचकः देवदत्तः, तद्वत् केवल यौगिकस्य पाचकशब्दस्य देवदत्तशब्देन सह प्रयोगः पाचकः देवदत्तः। तद्वत् केवल यौगिकत्वे नीलो घटः पाचको देवदत्तः इतिवत् पङ्कजं पद्मम् इति सह प्रयोग प्रसंगः। तस्मात् पङ्कज शब्दस्य रूढिरपि अवश्यम् अंगीकरणीया। तत्र प्राभाकरे विवरणग्रन्थे काचन युक्ति प्रदर्शिता मया पूर्वमुक्ता। प्रयोगप्राचुर्यात् पद्ममेव पङ्कज शब्देन बुध्यते न तु रूढ्या। एवञ्च पङ्कजम् इत्युक्ते एव पद्मस्य बोधात्
पंकजं पद्मम् इति पुनरुक्तिः नैव क्रियते। यद्यपि योगमात्रं, परन्तु पाचकशब्दात् पंकजशब्दस्य यौगिकस्य अयं विशेषः। पाचकशब्दः नियते पुरुषे नैव प्रयुज्यते, अनियतप्रयोगः। यः पाकं करोति स सर्वोऽपि। परन्तु पंकजशब्दस्य नियते कस्मिंश्चित् पुष्पविशेषे प्रयोगबाहुल्यं विद्यते। अतः पंकजम् इत्युक्तैव तस्य बोधः, पद्मस्य बोधो भवति, पुनः पद्मम् इति नावश्यकम्। परन्तु तस्य उदाहरणं दत्तं गोशब्दवत्। गोशब्दः नैकार्थः गौरस्ति इत्युक्ते शास्त्रादिमान् अस्ति इत्येव बोधो भवति, न तु वागस्ति इति वा पृथिवी अस्ति इति वा बोधः। परन्तु पंकजम् इत्युक्ते प्रयोगबाहुल्यात् पुष्पविशेषस्य स्मरणं भवति। पंकजम् इत्युक्ते पद्मत्वरूपजातिस्फुरणं कथम्? यदि पद्मत्वावच्छिन्ने न शक्तिः, पंकजम् इति केवलं यौगिकं, तर्हि पंकजातत्वधर्मः बुध्यतां, पद्मत्वरूपजातिविशेषस्य बोधः कथं स्यात्? अशक्यस्य बोधः शब्दान्न भवति। अतः जातिविशेषबोधार्थं पद्मं तथा च पंकजं पद्मम् इति प्रयोगः समीचीनः स्यात्, स्वारस्यकः स्यात्। अतः पद्मत्वरूपजातिविशेषबोधार्थं पंकजशब्दस्य रूढिः पद्मत्वावच्छिन्ने अवश्यम् अङ्गीकर्तव्या। गोशब्दस्य उदाहरणं दत्तम्। यद्यपि गोशब्दः बहुलं प्रयुज्यते शास्त्रादिमति, अथापि गोशब्दः निरुपपदः। वाचि प्रयुज्यते, वचने प्रयुज्यते, भूमौ प्रयुज्यते। गोदानं, भूदानम् इत्यर्थे गोदानं। निरुपपदं गोपदं यद्यपि प्रयोगप्राचुर्यं गवि, अथापि विशेषणान्तरं विहाय गोपदं वचने भूमौ च प्रयुज्यते। तद्वत् यदि पंकजशब्दः केवलं यौगिकः, रूढिर्नास्ति, तर्हि निरुपपदपङ्कजशब्दस्य प्रयोगः कुमुदे कुतो न स्यात्? प्रयोगबाहुल्येन पद्मस्य बोधः स्यात्, यथा गोशब्दे यस्य प्रयोगबाहुल्येन शास्त्रादिमतः बोधेऽपि निरुपपद गोशब्दः वचने भूमौ च प्रयुज्यते, तथा निरुपपद पंकजशब्दः कुमुदे कुतो न प्रयुज्यते? यदि योगमात्रं। प्रयोगप्राचुर्य सद्भावात् पद्मे प्रयुज्यताम्, अथापि पंकजं कुमुदम् इति प्रयोगः मुख्यः स्यात्। तस्मात् रूढिर्मास्तु, केवलं योगो अस्तु इत्यपि शंका नैव युक्ता प्राभाकराणाम्। इतः परं कश्चन लघुः विचारः अत्र प्रस्तूयते। योगरूढपदे योगवृत्तेः रूढेश्च समाहारो वा योगरूढिरिति पृथक् काचन तृतीया वृत्तिर्वा इति जिज्ञासा। तत्र अभिप्रायद्वयं श्रूयते। केचन दार्शनिकाः अत्र समाहार एव। यदि योगरूढ्योः योगः काचन वृत्तिः, रूढिः काचन वृत्तिः, तयोः समाहारः मेलनम् अत्र वर्तते।
इयं तृतीया काचन भिन्ना वृत्तिर्न इति केषाञ्चन अभिप्रायः। यदि समाहारात्मिका इयं वृत्तिः अतिरिक्ता स्यात् तर्हि असिद्धिः अनुमानदोषः, बाधः अनुमानदोषः, एतौ दोषौ पृथक्त्वेन परिगण्येते। बाधः पृथक् दोषः, असिद्धिः अनुमानस्य पृथक् दोषः। कस्मिंश्चित् हेतौ दोषद्वयमस्ति, असिद्धिः बाधश्च। किमयं तृतीयो दोषः भवति? दोषद्वयसमाहारेण दोषान्तरं यथा न भवति, वृत्तिद्वयसमावेशेन वृत्त्यन्तरं तथा न भवितुमर्हति। तस्मात् समाहारात्मिका इयं वृत्तिः न तृतीया अतिरिक्ता काचन इति कश्चन वादः। परन्तु इयं तृतीया काचन वृत्तिः अतिरिक्ता वृत्तिः इत्येव सुष्ठु इति भाति। एवं तर्हि असिद्धिः बाधः इति कश्चन पृथक् दोषः स्यात्? नैव। दोषस्य प्रयोजनं किम्? अनुमानस्य दुष्टता सम्पादनम्। असिद्धिरपि दुष्टत्वं सम्पादयति, बाधोऽपि अनुमानस्य दुष्टत्वं सम्पादयति। एवञ्च प्रत्येकेनापि दोषेण दुष्टत्वसम्पादनं भवति। अतः तयोः समाहारः अतिरिक्तो दोषः इति न परिगण्यते। परन्तु योगरूढौ पश्यन्तु, योगार्थः पङ्काज्जातः, सः भेको न भवति, तद्वारणार्थं रूढि स्वीक्रियते। एवञ्च केवल योगेन असम्पादितः अर्थः रूढ्या सम्पाद्यते। केवल रूढ्या अलभ्यः पङ्कजनि कर्तृत्वेन पद्मस्य बोधः योगेन सम्पाद्यते। तथा च एकेन अपरस्य अत्र गतार्थत्वं नास्ति। असिद्ध्या अपि अनुमानस्य दुष्टत्वं भवति, एवं बाधेनापि दुष्टत्वं भवति, पृथक् स्वातन्त्र्येण। तथा रूढ्या यत् प्रयोजनं तत् योगेन न सिद्ध्यति, योगेन यत् प्रयोजनं तत् रूढ्या न सिद्ध्यति। एकस्य अपरं पोषकमस्ति अत्र। तथा च योगस्य अतिप्रसक्तिवारिका रूढिः। पद्मत्वावच्छिन्न बोधात् पद्मपदात् यथा बोधो भवति तथा अतिरिच्य पङ्कजनि कर्तृत्वरूपबोधं जनयति योगवृत्तिः इति उभयोः अत्र मिलित्वा सार्थक्यं वर्तते इति कृत्वा इयं तृतीया काचन वृत्तिः न तु योगरूढ्यो समाहारः। तस्मात् इदं सम्पन्नमस्ति। अत्र समाप्यते मया। पदं चतुर्विधं, शक्तं पदं चतुर्विधं। योगः, रूढः, योगरूढः, यौगिकरूढश्च। तत्र अवयववृत्त्या अर्थप्रतिपादकः यौगिकः पाचकपदं, समुदायशक्त्या अर्थप्रतिपादकं रूढं घटादिपदम्। यत्र अवयवशक्ति विषये समुदायशक्तिरप्यस्ति, अवयवशक्ति प्रसक्ताम् अतिप्रसक्तिं समुदायशक्तिः निरुणद्धि तत् योगरूढम्। यः शब्दः योगेन एकमर्थं रूढ्या अपरमर्थं बोधयति स शब्दः यौगिकरूढः। इत्येवं पदचतुष्टयं न्यायसिद्धान्ते अङ्गीकृतं, क्वचित् सिद्धान्ते यौगिकरूढं परित्यज्यते। पदत्रयं यौगिकं रूढं योगरूढम् अङ्गीक्रियते। योगरूढिः न समाहारात्मिका काचन वृत्तिः किन्तु अतिरिक्ता इति तु अद्यतन निरूपणस्य फलितो अंशः। मन्ये
भवद्भिः सर्वैः श्रुतम् अधिगतं च स्यादिति ईश्वरं संस्मृत्य अत्र समाप्यते। हेलो हेलो बहु सुन्दरम् आचार्याः। इदानीं पादनं वसितं विषयः दीर्घः वर्तते, परन्तु समयस्तु स्वल्पः। सर्वानपि पक्षान् प्रतिपाद्य ते अन्ते न्यायमतमेव समर्थितवन्तः। इदानीं ये श्रोतारः सन्ति तेषु काचन जिज्ञासा चेत् प्रष्टुं शक्यते। ओम रविदत्त चालयतु। रविदत्त। अत्र काचन जिज्ञासाः सन्ति चेत् प्रश्नाः वा भवन्तः प्रष्टुं शक्नुवन्ति। स्वयन्त्रम् अन्म्यूट् इति कृत्वा भवन्तः तत्र प्रश्नान् समुपस्थापयन्ति चेत् भवतां स्वागतम्। ओम्। प्रणमामि आचार्याः। नमांसि श्यामसुन्दरः। तत्र तु एकेनैव पदेन अर्थद्वयम् उपस्थाप्यते। यदा पङ्कजपदेन पदं तु एकमेव, तेनैव अवयवशक्त्या पङ्कजनि कर्तृत्वम् अर्थः उपस्थाप्यते। कर्ता अर्थः समुदायशक्त्या च पद्मत्वेन पद्मम्। तत्र तु प्राच्यनैयायिकैः तु तत्र बाध्यबाधक भाव अङ्गीकारेण तत्र एकः एव अर्थः स्वीकृतः, परञ्च तत्र नव्यनैयायिकैः तत्र एकस्य अपरस्मिन् अर्थे तत्र अन्वयः कृतः। एवं स्वीकारे सति भवद्भिः सङ्केतोऽपि मध्ये कृतः। तत्र व्युत्पत्तिवादे एव प्रथमा व्युत्पत्ति एव भवति। शाब्दबोधे चैकपदार्थे अपरपदार्थस्य संसर्गः संसर्गमर्यादया भासते। तदानीन्तनकाले एतस्य नियमस्य का गतिः? वचो वा किं वा? समीचीनप्रश्नः। अयं विचारः व्युत्पत्तिवादे बच्चाध्या व्याख्याने सुष्ठु सविमर्शं निरूपितः। तत्र एकपदार्थे अपरपदार्थस्य संसर्गः इत्यत्र एक अपर इति पदद्वयं कुत्र विशेषणम्? एकं पदं तस्य अर्थः, अपरं पदं तस्य अर्थः, तयोः संसर्गः भासते इत्युक्तौ यदि पदे एक अपर इति विशेषणं भवति तर्हि आख्यातप्रत्यये एकेनैव पदेन उपस्थापितयोः अर्थयोः काल प्रयत्नयोः परस्परम् अन्वयः अस्ति। तत्र एकं पदम् अपरं पदम् इति पदद्वयं नास्ति। तस्मात् तत्र व्यभिचारः। अथ एक पदार्थः अपर पदार्थः, एकशब्दस्य पदार्थे अन्वयः, एक पदार्थः अपर पदार्थः। पदस्य एकत्वेपि पदार्थस्य भिन्नत्वमस्ति। ची इति पदमेकं, तस्य अर्थः प्रयत्नः कालः तौ भिन्नौ, तयोः अन्वयः। इति यदि अङ्गीक्रियते तर्हि नीलो घटः इत्यत्र अन्वयः न स्यात्। नीलपदार्थस्य नीलरूपवान् घट एव अर्थः, घटपदार्थस्यपि घटोऽर्थः। तत्र नीलपदार्थस्य घटपदार्थस्य च भेदो नास्ति। एकः पदार्थः अपरः पदार्थः नास्ति तत्र। तथा च पदार्थे अन्वये तत्र अनुपपत्तिः इति विचार्य अन्ततो गत्वा पदार्थे एव अन्वयः स्वीकृतः। तर्हि नीलो घटः इत्यत्र कथं परिहारः?
तत्र पदार्थभेदः पदार्थतावच्छेदकभेदप्रयुक्तः। अत्र नीलपदेन नीलरूपवान् घट एव उपस्थापितः, परन्तु घटः नीलरूपवत्तया बोधितः, घटपदेन घटत्वेन बोधितः। एवञ्च अत्र पदार्थतावच्छेदकम् एकत्र घटत्वम् एकत्र रूपवत्वं भिन्नम्, अतः पदार्थभेदः इति स्वीकृत्य तत्र अन्वयः स्वीकृतः। तद्वत् प्रकृते पंकजपदस्य पंकजनिकर्ता पद्मत्वावच्छिन्नः इति अर्थद्वयम्। तत्र अर्थे पदार्थतावच्छेदकस्य भिन्नत्वात् पदस्य एकत्वेपि एकः पदार्थः अपर पदार्थे अन्वेति इति स्वीकृत्य आख्यातप्रत्ययवत् अत्र उपपादनीयम् इति समाधिः। अवगतं वा? सुष्ठु अवगतम्। इदानीं तत्र अपरपदार्थे एकपदार्थे इत्यस्य निर्णीतो अर्थः कः इदानीं मया अधिगतः। कश्चन अन्यः प्रश्नः उदेति, तत्र लक्षणारूढ्यो को भेदः? लक्षणारूढ्योः रूढि लक्षणयोः कः भेदः? रूढिः शक्तिः, लक्षण शक्यसम्बन्धः। पश्यतु गंगायां घोषः, अत्र रूढोऽर्थः प्रवाहः, लाक्षणिकोऽर्थः तीरम्। एवञ्च शक्यार्थस्य रूढार्थस्य सम्बन्धः लक्षणम्। रूढिः एकस्य पदस्य अर्थे मुख्या वृत्तिः, तथा च गंगापदस्य रूढिः प्रवाहे प्रवाहसम्बद्धतीरे लक्षण, तथा च लक्षण कादाचित् रूढिबाधे एव। रूढ्यर्थः सार्वत्रिकः, बाधे सत्येव लक्षणा क्रियते इति रूढि लक्षणयोः भेदः। तत्र पुनः अत्रैव कश्चन अन्यः प्रश्नः उदेति, तत्र शक्तं पदम् इति नैयायिकानां परिभाषा लक्षणं तत्र। परञ्च यद् गंगायां घोषः अत्र वयं पश्यामः चेत् तदा गंगापदशक्ति भागीरथखातावच्छिन्न जलप्रवाहे अस्ति। यदा गंगापदं भागीरथखातावच्छिन्नं बोधयति तदा गंगापदं शक्तं। परञ्च यदा गंगापदं तटं बोधयति तदा तु तत्र लक्षणा संघटिता। कथं पदत्वं तत्र भवेति? शक्यभावात्, शक्तेः अभावात्। सत्यं। गंगापदम् इति उच्यते प्रवाह रूप रूढ्यर्थम् आश्रित्य। शक्तं पदम् इति परिभाषा रूढिमाश्रित्य उच्यते, न तु लाक्षणिकार्थम् आश्रित्य। अतः तत्र लाक्षणिकत्वदशायामपि शक्तिरस्त्येव गंगापदस्य, परन्तु शक्यार्थस्य वाक्यार्थे अन्वयः नास्ति। शक्यार्थो अस्ति, विवक्षा नास्ति, तज्ज्ञानं न भवति। अतः तदानीमपि शक्तत्वं नैव व्याहन्यते, बोधो न भवति तावदेव। अधिगतम्? सम्यक् सम्यक्। पृच्छन्तु महाभागः। हेलो।
हलो धनंजय ध्वनिः नागच्छति धनंजय महोदय। धनंजय न श्रूयते। यः कोऽपि आं भवन्तः अत्र लिखित्वापि प्रष्टुं शक्नुवन्ति। चैट बॉक्स इति अस्ति, तत्र लेखयितुं शक्यते। धनंजय भवतां यन्त्रे एव त्रुटिः अस्ति, अतः चैट बॉक्स माध्यमेन पृच्छन्तु, तावत्पर्यन्तं कश्चित् अन्यः पृच्छेत्। पुनः हलो हलो अन्यस्य कस्यापि प्रश्नः कविदत्त पृच्छतु। ओम इदानीं कस्यापि प्रश्नः अत्र जिज्ञासा वा अस्ति चेत् भवन्तः प्रष्टुं शक्नुवन्ति। ओम पृच्छताम्। श्रूयते मम ध्वनिः? आम् आचार्यः, श्रूयते। आर्य नमस्ते। अहमस्मि अर्जुनः, मणिपाल क्षेत्रे कार्यं कुर्वन् अस्मि। श्रूयते वा? भवच्चिचे एव। मम प्रश्नः एवमस्ति, इदानीं रूढ्यर्थः एवं नाम शक्तेरर्थः एवं लक्षणायाः अर्थः इति गङ्गायां घोषः इत्यत्र अर्थद्वयं भवति, किन्तु समानार्थकं रूढ्यर्थस्य लक्षणार्थस्य च समानार्थकत्वं कदापि भवितुं शक्यते वा? समानार्थकत्वं नाम किञ्चित् विवरीयताम्। नाम इदानीं गङ्गायां घोषः इत्यत्र गङ्गायाम् इत्यस्य रूढ्यर्थः प्रवाहे एवं लक्षणार्थः तीरे इति अस्ति, किन्तु मम प्रश्नः अस्ति वा यदि यः कोऽपि पदं यत्किमपि पदं यत्र रूढ्यर्थः लक्षणार्थश्च समान एव इति। तथा न भवति भोः, तथा न भवितुमर्हति। यः लाक्षणिकः यत्पदस्य यः अर्थः लाक्षणिकः सः लाक्षणिक एव रूढः कदापि भवितुं नार्हति। यतः रूढिः गौणीवृत्तिः मुख्यावृत्तिः लक्षणा गौणीवृत्तिः। एकस्य पदस्य एकस्मिन्नर्थे गौणी मुख्या च वृत्तिः न भवितुमर्हति। परन्तु इयं जिज्ञासा कृता अस्ति शास्त्रेषु, एकदैव लक्षणया शक्त्या च पदं प्रयोक्तुं शक्यते वा? इदानीं गङ्गायां मीनघोषौ इति प्रयोगः। अत्र गङ्गा शब्दस्य रूढः अर्थः प्रवाहः, प्रवाहे मीनः। लाक्षणिको अर्थः तीरं, तीरे घोषः। एवञ्च लाक्षणिकं शक्यार्थं च एकदैव स्वीकृत्य गङ्गायां मीनघोषौ इति प्रयोगः साधुर्वा इति तु चिन्तितं शास्त्रे। तत्र नैयायिकानां स्पष्टम् उत्तरम् अस्ति, सकृदुच्चरितः शब्दः सकृद्वृत्त्या अर्थं गमयति। एकवारं प्रयुक्तः शब्दः एकया वृत्त्या अर्थं गमयति, शब्दस्य विरम्य व्यापारो नास्ति, अतः अयं प्रयोगः असाधुः इति। परन्तु भवत् विवक्षानुसारेण
एक एव शब्दः एकस्मिन्नर्थे रूढः लाक्षणिकश्च भवेद्वा इति प्रायः न कथञ्चित् भवेत् तद्विरुद्धम्। धन्यवादः महोदय। धन्यवादः। इदानीं शब्दः श्रूयते खलु? अहं धनञ्जयः, शब्दः श्रूयते? धनञ्जय श्रूयते, वदतु। श्रूयते। आचार्य, तत्र अयं प्रश्नः अस्ति, काव्यप्रकाशे लक्षणा आरोपिता क्रिया इति उक्तम्। अस्य तेषाम् आशयः एवमस्ति, अर्थे लक्षणा अस्ति, सा शब्दे आरोप्यते इति। वयं वदामः तत्र गंगा शब्दः लाक्षणिकः इति नैयायिकमतरीत्या वदामः। वदन्ति तत्र स्रोतः लाक्षणिकं, स्रोतसि या लक्षणा अस्ति सा शब्दे आरोप्यते इति। एवं प्रक्रिया नैयायिकैः अङ्गीकृता वा अथवा नैव? नैयायिकैः शक्यसम्बन्धः लक्षणा इत्यङ्गीकृतम्। अत्र काचन समस्या भवति। गंगा शब्दस्य शक्यार्थः प्रवाहः, प्रवाहस्य सम्बन्धः तीरे वर्तते। तर्हि प्रवाहसम्बन्धः तीर प्रवाहयोर्मध्ये। इयं लक्षणा कथं भवेत्? लक्षणा शब्दे भवेत्। अतः मीमांसकैः आरोपिता क्रिया। तत्र प्रवाहतीरयोः सम्बन्धः प्रवाहे तीरे च विद्यते, सः सम्बन्धः शब्दे आरोप्यते इति। परन्तु नैयायिकैरत्र अङ्गीक्रियते स्वशक्यार्थसम्बन्धः। स्वं शब्दः, स्वशक्यः प्रवाहः, तत्सम्बन्धः तीरे। एवञ्च शब्दस्य तीरस्य च इदानीं सम्बन्धः उक्तः भवति। अतः तीरे शब्दस्य कश्चन सम्बन्धः आगतः इति कृत्वा लक्षणा आरोपिता न भवति, शब्दगतः कश्चन सम्बन्धविशेषः इति नैयायिकानां मतम्। तर्हि यत्र कुत्रापि लक्षणाङ्गीक्रियते चेत् सा परम्परा सम्बन्धः एव भवति। सत्यं सत्यं नैयायिकानां रीत्या। यथा तैः द्विरेफपदम् उदाहरणं दीयते। यद्यपि द्विरेफपदस्य योगलभ्योऽर्थः रेफद्वयविशिष्टं पदं, तच्च भ्रमरपदं, तस्य वाच्यः कीटः, सः भ्रमणपदेन रक्ष्यते। तत्र सम्बन्धः कः? स्ववाच्य रेफद्वयघटित पदवाच्यत्वं सम्बन्धः। संभ्रमर इति पदं द्विरेफपदं, स्ववाच्यं रेफद्वयं, रेफद्वयघटितपदं भ्रमरपदं, तत्सम्बन्धः कीटे इति। कीट द्विरेफपदयोरेव परम्परा सम्बन्धः स्वीकृतः। अतः लक्षितलक्षणायैभिः नाङ्गीकृतः। लक्षितलक्षणा नाङ्गीक्रियते, सर्वापि लक्षणा एव इति। लक्षणा एव भवतु। अस्तु, धन्यवादः। यथा तत्र मीनघोषौ इति काचन व्युत्पत्तिः भवद्भिः कृता। तत्र कथं नाम यथा संप्लववादिनो नैयायिकाः तथा वृत्तौ अपि एवम् उभयवृत्तिः कथं नाम न संगच्छेत। यदि नाम तत्र तीरे सन्ति वृक्षाः घोषा वा, प्रवाहे मत्स्याः नक्राः वा, तर्हि नाम उभयथा तत्र वाक्यव्युत्पत्तौ शाब्दबोधे तथैव यदि वृत्तिः क्रियते भिन्नतया तर्हि कथं नाम न सम्भवति इति कश्चन प्रश्नः। समीचीनः। यद्यपि गङ्गाशब्दस्य शक्तिवृत्त्या प्रवाहः बोध्यते, तत्र मीनो वा नक्रो वा अस्ति। लक्षणावृत्त्या तीरं बोध्यते,
तीरे घोषः अस्ति, अतः गंगायां मीनघोषौ इति प्रयोगः साधुः कुतो न भवति इति। पश्यन्तु, शब्दश्रवणमात्रेण शब्दस्य मुख्यवृत्तिः यत्र तस्य स्मरणं भवति। गंगा शब्दश्रवणमात्रेण रूढस्य अर्थस्य प्रवाहस्य स्मरणं भवति। तस्य अन्वयश्चेत् पदार्थान्तरेण बाधितः, तदनन्तरम् अमुख्यार्थस्य स्मरणं शब्दबोधः। प्रकृते गंगायां मीनघोषौ इत्यनेन गंगाशब्देन प्रवाहरूपः अर्थः स्मृतः रूढ्या मुख्यत्वात्, तस्य मीनेन साकम् अन्वयः जातः गंगायां मीनः। तथा च चरितार्थ शब्दः स्वव्यापारेण विरतः। यदा एको बोधः जातः तदा शब्दः व्यापारात् विरतः। सः जडः, विरम्य व्यापारो नास्ति। एकं बोधं जनयित्वा पुनः बोधान्तरं स एव शब्दः जनयितुं न शक्यते। परन्तु पुनः घोषशब्दान्वयार्थं गंगा शब्दः अनुसन्धीयते मनसि। एवञ्च गंगायां घोषः, परन्तु प्रवाहे घोषो बाधितः, अतः गंगातीरे घोषः इत्येवम् एकवारं जातात् शब्दात् अर्थस्मरणे अन्वयबोधे च जाते पुनः पदान्तरमस्ति इति कृत्वा गंगापदं पुनः बुद्धौ आलोच्य तत्र मुख्यार्थवादं गृहीत्वा ततः अमुख्यार्थस्य तीरे घोषः इति बोधः। युगपत् बोधद्वयं नैव भवितुमर्हति, यतः वाच्यार्थबोधः शीघ्रं भवति, तावत् शीघ्रं लाक्षणिकार्थस्य बोधो न भवति। तत्र मुख्यार्थबाधानुसन्धानम् आवश्यकं, ततः अमुख्यार्थस्य स्मरणं भवितव्यं, ततः अन्वयबोधः। एवञ्च एको बोधः शीघ्रं जायते, एको बोधः पश्चात् जायते। एवञ्च कालभेदसत्त्वात् उभयबोधयोः तत्र पूर्वं जातं पदज्ञानं नश्यति, ज्ञानं क्षणिकं, पुनः तत्पदम् अनुसन्धाय बोधः वक्तव्यः। तर्हि वाक्यद्वयतुल्यं जातं, गंगायां मीनः, गंगायां घोषः इति वाक्यद्वयानुसन्धानेनैव तत्र बोधः इति नैयायिकसिद्धान्तः। अस्तु, तत् सम्यगेव सिद्धान्तस्तु स एव वर्तते। एकत्र आचार्याः बि.के. मोतिलाल् महोदयाः ते तत्र युरूढिपदं विचारयन्तः पंकजपदे इति एवं वदन्ति तत्र यश्च खलु भाषायाः स अज्ञातो वर्तते, यत् कस्मिन् काले अन्यान् अर्थान् तत्र परिहृत्य पंकजशब्दाः रूढो जातः पद्मे अर्थे एव। तर्हि तत्र चिन्ता भवति, तत्र एकं भवति यथा विष्णुसहस्रनामे यानि नामानि गौणानि, तर्हि तत्र भवति एपिथेट् अपि च नेम्। किञ्चित् नाम भवति, किञ्चित् गुणक्रियात्मकः शब्दः भवति। तर्हि पङ्कजशब्दः तथैव पद्मशब्दस्य एपिथेट् वर्तते, अर्थात् किञ्चित् गुणम् आदधत तत् पदं पङ्कात् जायमानं किमपि वस्तु, विशिष्टं वस्तु तावत् बोधयति इति किञ्चित् मनसि आगच्छति पाश्चात्यचिन्तनदृष्ट्या योगरूढिपदविषये। परन्तु अत्र नैयायिकानां दृष्टिरस्ति, पङ्कजपदश्रवणमात्रेण युगपत्
पंकजात पद्मस्य बोधो भवति। एवञ्च गुणबोधः गुणिनः आश्रयस्य बोधः युगपद्भवतः। पंकजातं किम् इति आलोच्य तदनन्तरं पार्ष्टिकबोधः अयं न भवति। पंकजशब्दश्रवणसमनन्तरमेव पंकजातं पद्मम् इति चेत् बोधः भवति। तर्हि गुणविशिष्टद्रव्यबोधे अत्र वृत्तिद्वयम् आवश्यकम्। गुणबोधे काचन वृत्तिः, द्रव्यबोधे अपरा वृत्तिः। युगपद्बोधसद्भावात् मुख्यैव वृत्तिः रूढिः योगश्च अत्र अङ्गीकर्तव्यः। अतः इदं गौणमपि नाम भवितुमर्हति, रूढमपि। तत्र अस्माकं द्वैतसिद्धान्ते कश्चन अभ्युपगमः अस्ति। वैदिकाः सर्वे शब्दाः योगरूढाः, योगवृत्त्या गुणं गमयन्ति, रूढिवृत्त्या व्यक्तिविशेषं बोधयन्ति। सकृदेव तद्वत् पंकजपदम् इति। श्रूयते? जी आचार्य। आचार्यः अत्र चैट बॉक्स मध्ये एकं प्रश्नमस्ति। आचार्याः किम् एष विषयः ऋग्वेदभाष्ये आचार्यैः कथितो वा? ऋग्भाष्ये एवं ऋग्भाष्ये कथितमस्ति। ब्रह्मसूत्रे मुख्यतः तत्र वसन्ते वसन्ते ज्योतिषा यजेत इत्यत्र वाक्यमिदं समग्रं ज्योतिष्टोमयागः वसन्तकाले कर्तव्यः इति वदति। परन्तु पददृष्ट्या वसन्ते इति भगवन्नाम योगरूढं तत् ज्योतिषा इति। एतद् आचार्याः मनस्सुत्वा एवं मनसि भवति यथा गौशब्दोऽपि गोशब्दाः किं नाम सर्वेपि शब्दाः लोकेपि तथैव किञ्चित् प्रमाणेन योगरूढाः न सन्ति वा? किञ्चित् भवतु नाम यौगिकतायाम् आधिक्यं वा रूढित्वे आधिक्यं वा, परन्तु प्रत्येकं पदं किञ्चित् योगरूढं तत्र वैयाकरणानां केचन एवं वदन्ति वैयाकरणाः सर्वे शब्दाः निष्पन्नाः, अतः सर्वेषां शब्दानां योगः अस्त्येव, सर्वे शब्दाः यौगिकाः इति। अव्युत्पन्नाः उणादयो अव्युत्पन्नाः इति रूढाश्च आवश्यकाः इति वैयाकरणानाम् अभ्युपगमः इति भवन्तः एव जानन्ति। परन्तु पश्यन्तु, आ इति एकाक्षरपदमस्ति। आ इति व्यासः, पुराणर्षिः इति आ इति व्यासस्य नाम। एकाक्षरकोशे बहवः शब्दाः पठ्यन्ते। तत्र तु अवयवार्थः वक्तुं नैव शक्यते, रूढिः अवश्यम् अङ्गीकर्तव्या। ओम आचार्यः अत्र चैट बॉक्स मध्ये एकः प्रश्नः अस्ति, एका भगिनी पृष्टवती। गंगायां घोषः अत्र रूढि एव, योगरूढि अपि अस्ति वा? अस्ति चेत् कथं योगः भवति इति प्रश्नः। पश्यन्तु, गंगायां घोषः इत्यत्र लक्षण अङ्गीक्रियते। एवं प्रश्नः कर्तव्यः, गंगा शब्दः किं लाक्षणिकः आहोस्विति रूढः इति। अस्य प्रश्नस्य इदम् उत्तरं, तत् सन्दर्भभेदेन लाक्षणिकोऽपि भवति रूढोऽपि। योगस्तु
तत्र नाङ्गीकृतः नैयायिकैः। प्रवाहविशेषावच्छिन्ने सः रूढः प्रयोगभेदेन कदाचित् लाक्षणिकोऽपि भवति। यदा गंगायां घोषः इति पठ्यते तदानीं लाक्षणिकः, यदा गंगायां मीनः इति उच्यते तदानीं रूढः। एवञ्च सन्दर्भभेदेन एक एव शब्दः कदाचित् रूढः, कदाचित् यौगिकः, कदाचित् लाक्षणिकः। तथा च गंगा शब्दः सर्वथा यौगिकः इति नाङ्गीक्रियते इति। ओम। आचार्यः एकः प्रश्नः, एका जिज्ञासा मम अस्ति। यथा योगरूढौ शब्दार्थयोः सम्बन्धः कथं नित्यः भवति वा, कथं अनित्यः इति वक्तुं शक्यते? नैयायिकमते शब्दार्थयोः इच्छा संबन्धः, तत्र इच्छा शक्तिः इति मते ईश्वरेच्छायाः नित्यत्वात् ससम्बन्धः नित्यः। इच्छा मात्रं शक्तिः इति काचन परिभाषा अस्ति। तदानीम् इच्छापदेन ग्रहीतुं शक्यते। इदानीं घटशब्द, तो घटशब्दस्य ईश्वरेच्छा अस्ति। घट और पॉट एतेषां शब्दानां ईश्वरेच्छया एतानि नैव उच्चरितानि। यद्यपि कार्यमात्रं प्रति ईश्वरेच्छा हेतुः घटशब्दात् अथवा पाठ शब्दात् घटबोधेऽपि ईश्वरेच्छा कारणं, परन्तु पाठ शब्दात् कम्बुग्रीवादिमान् बोध्यो भवतु इति विशिष्य ईश्वरस्य इच्छा नास्ति। तदानीम् इच्छा मात्रं शक्तिः, सा इच्छा अनित्या। तस्मात् तत्र शक्तिरपि अनित्या। यदि आधुनिकेच्छा शक्तिः तर्हि शक्तिरनित्या। यदि ईश्वरेच्छा शक्तिः तर्हि शक्तिः नित्या। सर्वथा तो नैयायिकैः यथा मीमांसकाः वेदान्तिनः वा शक्तिः नाम पदनिष्ठः कश्चन धर्मविशेषः सः इति नैव अङ्गीक्रियते। वह्निगतशक्तिः दाहं करोति इति वेदान्तिनां मीमांसकानां मतं, वह्निर्दहति इति नैयायिकानां मतं। शब्दः अर्थं बोधयति, न तु शब्दे काचन शक्तिः अर्थबोधकशक्तिः। अतः शक्तिः पदनिष्ठः अतिरिक्तः कश्चन पदार्थः इति तु सर्वथा नाङ्गीकुर्वन्ति। ईश्वरेच्छा शक्तिः इति मते शक्तिः नित्या, इच्छा मात्रं शक्तिः इति मते क्वचित् शक्तिः अमुख्या। ओम, धन्यः। ओम, इदानीं समापयामः वा गुरवः? अन्यः नास्ति प्रश्नः कश्चन मन्ये? ओम। कति श्रोतारः सन्ति? महोदय, आदौ 50 श्रोतारः आसन्, इदानीं 30 श्रोतारः। गुरुजी धन्यवादः। From Chennai, Saraswati Murali. I really enjoyed all the shabdas you were saying and the meanings. Thank you, sir. Thank you very much. Thank you. Thank you, sir. Thank you, sir. ओम, तर्हि इदानीम् अस्यां व्याख्यानमालायाम् एतद् व्याख्यानम् अत्र वयं निमेषयामः। कल्याणमन्त्रेण पुनः 12 वादने
अग्रिमं व्याख्यानं भविष्यति। प्रोफेसर विभा अग्रवाल ओम इदानीं निवेद्यन्ते डॉक्टर विभा अग्रवाल महोदय यत् ताः कृपया अत्र वाचिकं धन्यवादज्ञापनं तावत् कुर्वन्तु इति। डॉक्टर विभा अग्रवाल महोदय। क्षमतां गुरवः, मन्ये न सन्ति महोदय। न सन्ति? न। अच्छा अच्छा, न सन्ति। ओम तर्हि इदानीम् ओम आचार्याणां हार्दं वयं धन्यवादान् ज्ञापयामः। पुनः ये अत्र समुपस्थिताः श्रोतृबन्धवः तेषामपि हार्दं कार्तज्ञं ज्ञापयामः। पुनः 12:00 अग्रिमे व्याख्याने समुपस्थिताः भविष्यामः इति तावत् कल्याणमन्त्रेण एतस्य निमेषं कुर्मः। ओम ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्तिः। नमांसि सर्वेषां। प्रणमामः प्रणमामः आचार्यवर्यान्। नमो नमः गुरुकुले। नमो ओम नमः सर्वेभ्यः, नमो गुरुभ्यः। धन्यवाद गुरुजी। नमांसि। राजलक्ष्मी।